इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। ओमान देशस्य तटे एकस्याः नौकायाः उपरि सद्यः एव कृताक्रमणं भारतेन निन्दितं, यस्मिन् 3 भारतीय नागरिकाः मृताः। नवदिल्ल्याम् अन्तर्मन्त्रीय मण्डलीय वार्ताहर सम्मेलनम् अभिसम्बोधयन् विदेश मन्त्रालयस्य प्रवक्ता रणधीर जायसवालः अवदत् यत् सर्वकारेण अमेरिका देशस्य चार्टरी अफेयर्स इत्येतान् आहूय प्रबलं विरोधं प्रकटितम् अस्ति इति। सः अस्मिन् प्रदेशे नौकायानस्य उपरि निरन्तरम् आक्रमणानि अतीव चिन्तास्पदं वर्णितानि, तथा च शान्तिं स्थिरतां च पुनः स्थापयितुं संवादस्य कूटनीतेः च आह्वानम् अपि अकरोत्। गल्फ क्षेत्रस्य अपरसचिवः असीम आर महाजनः अवदत् यत् सर्वकारः पश्चिम एशिया क्षेत्रस्य स्थितिं निकटतया निरीक्षमाणः अस्ति। भारतीय अभियानेन च अहोरात्रं सहायता सेवाः अपि आरब्धवन्तः। सः अवदत् यत् अस्मिन् मासे 8 दिनाङ्के ओमान देशस्य समीपे लक्षिताः MT मारिवेक्स नौकायाः सर्वे 24 भारतीयाः कर्मचारिणः सुरक्षिततया रक्षिताः सन्ति। ते शीघ्रमेव स्वदेशं प्रत्यागमिष्यन्ति इत्यपेक्षा अस्ति। पट्टन नौवाहन जलमार्ग मन्त्रालयस्य अपरसचिवः मुकेश मंगलः अवदत् यत् मृतानां नाविकानां परिवारान् सीमेन वेलफेयर फंड सोसाइटी इत्यस्य माध्यमेन प्रत्येकस्मै 10 लाख रूप्यकाणाम् अनुग्रहराशिः प्रदीयते। ध्वजेन युक्त MT जलवीर इत्यस्मिन् स्थिताः सर्वेपि 20 भारतीय कर्मचारिणः सुरक्षिताः सन्ति। निर्वासन प्रयासाः च प्रचलन्ति। अत्रान्तरे देशे उर्वरकस्य इन्धनस्य च आपूर्तिः स्थिरा अस्ति इति प्रशासनेन आश्वासितम्। उर्वरक विभागस्य अपरसचिवा अपर्णा एस शर्मा इत्येषा अवोचत् यत् पर्याप्तानि भण्डाराणि उपलभ्यन्ते। अनेक देशैः आयातः च सुनिश्चितः अस्ति। पेट्रोलियम प्राकृतिकेन्धन मन्त्रालयस्य संयुक्त सचिवा सुजाता शर्मा इत्येषा अकथयत् यत् आन्तरिक शोधनागाराणि उच्चक्षमतया कार्यं कुर्वन्ति। अशोधित तैलस्य, पेट्रोल इत्यस्य, डीजेल इत्यस्य, LPG इत्यस्य, प्राकृतिकेन्धन इत्यस्य च आपूर्तिः अप्रभाविता अस्ति इति सा अवोचत्। प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् साम्प्रतं विश्वम् अनिश्चिततायाः अस्थिरतायाश्च कालम् अनुभवति, परं भारतदेशः आत्मविश्वासेन दृढसङ्कल्पेन च अग्रे सरति। नवदिल्ल्यां राष्ट्रपति भवने नीति आयोगस्य 10 शासक परिषदः अध्यक्षतां कुर्वन् सः अकथयत् यत् यथा भारतं विकसित भारतस्य लक्ष्यस्य समीपं गच्छति, तथा केन्द्र राज्य सर्वकारयोः उत्तरदायित्वं वर्धयन्ति। तेन भणितं यत् राज्येषु पारस्परिक सहयोगः, संवादः, विचाराणाम् आदानप्रदानम् आवश्यकं भवेत्। विषयेऽस्मिन् नीत्यायोगः महत्वपूर्णां भूमिकां निर्वाहयति। भारतेन प्रतिरक्षण व्याप्तिं सुदृढं कर्तुं सार्वजनिक स्वास्थ्य रक्षणार्थं च प्रयत्नान् समर्थयितुं माल्दीव्स देशं प्रति 20,000 यावत् खसरा सूच्यौषधीनां प्रायः 3 टन चिकित्सा सामग्रीं च प्रेषितम्। विदेश मन्त्रालयः अवदत् यत् एतत् सहयोगं द्वीपराष्ट्रे वर्धमानानां खसरा प्रकरणानां निवारणे साहाय्यं करिष्यति, तथा च माल्दीव्स सर्वकारस्य प्रतिक्रिया उपायान् सुदृढं करिष्यति इति। तस्य नेबरहुड फर्स्ट विजन महासागर इत्येतयोः अन्तर्गतं भारतं माल्दीव्स देशेन सह संयुक्त प्राथमिकतासु निकटतया कार्यं कर्तुं प्रतिबद्धम् अस्ति। सूचना प्रसारण मंत्री अश्विनी वैष्णवः राजस्थाने जैसलमेर जनपदे रामगढ़े 20 किलोवाट क्षमतायुक्तस्य FM प्रेषकस्य आभासीय उद्घाटनम् अकरोत्। गृहकार्यस्य अधिक मान्यता प्रदातुं सम्प्रवर्तित एकस्मिन् ऐतिहासिके निर्णये भारतीय सर्वोच्च न्यायालयेन
ह्यः निर्णयः स्वीकृतः यत् गृहिण्यः स्वकुटुम्बानां भविष्य चरित्रनिर्माणे च महत्त्वपूर्णां भूमिकां निर्वहन्ति, अतः ताः राष्ट्रनिर्मात्री इत्यनेन सम्मानेन सम्मानिताः। न्यायालयेन प्रतिपादितं यत् गृहव्यवस्थापनं कुर्वत्यः महिलाः केवल गृहिण्यः इति न कथनीयाः, यतोहि शब्दोऽयं समाजे तासां योगदानं न्यूनं करोति। प्रशासनेन एथेनाल् मिश्रितात् पेट्रोल् उत्पादशुल्कम् अपसारितम्। वित्तमन्त्रालयेन एकया अधिसूचनया प्रकाशितं यत् 22तः 30% एथेनाल् मिश्रित पेट्रोल् उत्पादं केन्द्रीय उत्पादशुल्कं श्रेण्यात् पूर्णतया विमुक्तम् इति वार्ताः। धन्यवादाः।